श्रीगुरुभ्यो नमः अभिवादये। सर्वेभ्यः अस्माकं कथाकुटीरं प्रति पुनः स्वागतम्। आगच्छन्तु, कश्चन नूतनकथां प्रवक्ष्यामि। यदा महाभारतयुद्धानन्तरं भीष्मपितामहः शरशय्यायामासीत् तदा युधिष्ठिरादयः सर्वेपि पाण्डवाः तस्य निकटं श्रीकृष्णेन साकं गतवन्तः। राजनीत्याः उपदेशं कुर्वन्तु इति च सम्प्रार्थितवन्तः। तदवसरे एव युधिष्ठिरः एवं तं पप्रच्छ यत् अयि पितामह, मम एषा शङ्का वर्तते यत् यदि कश्चन नृपतिः, कश्चन राजा अयिभिः बलशालिभिः बहुभिः आवृतः अस्ति, तदा केन सह तस्य मैत्री स्यात्, केन सह वैरं स्यात्, तेन किं कर्तव्यं भवति, इदं मह्यं वद इति सः प्रार्थनां चकार। इदं श्रुत्वा सन्तुष्टः भीष्मपितामहः वदति यत् अये युधिष्ठिर, भवता अतीव रम्या प्रश्ना पृष्टा अस्ति, अस्य उत्तरं च दास्यामि, सावधानचित्तः सन् शृणु इति। तदा सः एकां लघुकथां प्रवक्ष्यति। एकस्मिन् अरण्ये कश्चन महावटः आसीत्। तस्य मूले एव पलितनामकः कश्चन मूषकः वसति स्म। तस्य उपरिस्थानां पक्षीणां खादन् तस्य शाखासु लोमशनामकः बिडालश्च आसीत्। तस्य वनस्य निकटे एव अपि कश्चन किरातः आसीत्। प्रतिदिनं च सः कश्चन स्नायुनिर्मितं जालं स्वीकृत्य वटस्य अधः प्रसारं करोति स्म। प्रतिदिनम् अपि कश्चन प्राणिः तत्र पतित्वा तस्य भोजनं भवति स्म। एतदवसरे अतीव बुद्धिमान् अपि लोमशः तस्मिन् जाले पतितः। सः बहुधा प्रयत्नं कृतवान्, किन्तु बहिरागन्तुम् अशक्तः जातः। एतस्मात् सः अतीव खिन्नः सन् उपविष्टः आसीत्। इदं दृष्ट्वा मुदितः पलितः किं कृतवान् नाम, शत्रोस्तु सङ्कटः, मम किम्, अहो आनन्दः, गत्वा सः यत् मांसखण्डं खादितुम् इच्छति ननु, तत् जाले कश्चन मांसखण्डम् आसीत्, तद् अहमेव खादामि, तच्च तस्य पुरतः इति निश्चयं कृत्वा जगाम पलितः। गतवान्, मांसखण्डं च खादितवान्। एतदवसरे सः एवं दृष्टवान्, तत्र कश्चन रक्ताक्षः नकुलः एवं पश्यति स्म। सः च जिह्वां प्रसार्य, कथा खादामः एनं मूषकम्, अतीव मधुरः अस्ति, अतीव हृष्टपुष्टः च अस्ति, कदा बिडालात् दूरः एषः आगच्छति ननु, तथैव खादामः एनम् इति सः प्रतीक्षां करोति स्म। पलितः भीतः, भीत्या सः उपरि दृष्टवान्। तत्र किं हू हू इति नादं कुर्वन् कश्चन उलूकः पश्यति स्म। एषः मूषकः तु अतीव स्वादु भवेदेव। यदा अस्य बिडालस्य निकटं सः नास्ति, नाम तस्मात् दूरः सः अस्ति ननु, तदा अस्य भोजनं करिष्याम्यहमिति निर्धारं कृतवान् आसीत् सः उलूकः। इदानीं पलितस्य का गतिः? पुरतः वैरी बिडालः, तत्र तु तमेव खादितुम् इच्छुः नकुलः, उपरि च अन्यः शत्रुः उलूकः। इदानीं शत्रुभिः आवृतः अस्ति पलितः। किन्तु नीतिशास्त्रज्ञः बुद्धिमान् च पलितः किं कृतवान् नाम, सः नीतिशास्त्रकृतां वाक्यान् स्मृत्वा सः चिन्तितवान् यत् नीतिशास्त्रे एवम् उक्तमस्ति यत् यदि कश्चन धीरः बुद्धिमान् च अस्ति, तस्य कदापि भीतिः न स्यात्, यथाशक्ति सः प्राणावनार्थं स्वप्राणावनार्थं प्रयासं करोति इति। तदा सः चिन्तितवान्, अत्र कस्य बलहीनता अस्ति, केन सह मम मैत्री भवेत् इति चिन्तितवान्। तदा च बिडालं लोमशं दृष्ट्वा सः उक्तवान्, अये लोमश, अत्र पश्य, भवते तु प्राणसङ्कटः अस्ति,
श्वः सः किरातः आगत्य त्वां खादयिष्यति। मम च प्राणसङ्कटः, अहं शत्रुभिः आवृतः अस्मि। इदानीं यदि भवान् मह्यम् आश्रयं दास्यति चेत् मह्यं कश्चन उपायं वर्तते, तस्मात् भवतः मोचनं करोमि इति पलितः उवाच। भीतः लोमशस्तु अङ्गीकृतवानेव, तस्मात् पलितः तदङ्कमारुह्य सुखेन निद्राणवान्। इदं दृष्ट्वा चिन्तितवान् नकुलः यत् अरे किं जातमत्र, परस्परवैरी अपि पलितलोमशौ इदानीं मैत्र्या युक्ताः एवं सन्ति। न इदानीमेनं मूषकं खादितुम् अहं न शक्नोमि इति नकुलः चिन्तितवान्। किन्तु तस्य उलूकस्यापि सा एव चिन्ता आसीत्, तस्मात् तौ उभावपि निष्क्रान्तौ। इदानीं लोमशः पलितम् उत्थाप्य उक्तवान् यत् अये पलित, इदानीं भवतः कार्यः सुसम्पन्नः, ममापि मोचनं कृत्वा प्राणभिक्षां देहि इति उवाच लोमशः। तदा पलितः वदति यत् अस्तु अस्तु, अनुक्षणं करिष्यामि इत्युक्त्वा सः शनैः स्नायूनां दंशनं प्रारब्धवान्। किन्तु लोमशः उवाच यत् पलित, किमर्थं मत्कार्यस्य विलम्बं करोषि? किं मम मरणमिच्छसि? मम वञ्चनं कर्तुमिच्छसि? तथा मा कुरु, भवते तु अहं सहायं कृतवान् अस्मि ननु इति। तदा पलितः वदति अरे मित्र, मह्यं तथा यत्किमपि दुरालोचनं नास्ति, अवश्यं त्वां मोचयिष्यामि, किन्तु किञ्चित् प्रतीक्षां कुरु। यदि अकाले क्रिया जायते तर्हि तस्य दुष्फलितं भवति इति पलितः उक्तवान्। तदा लोमशः उक्तवान् यत् किन्तु मम मोचनेन मम अतीव क्लेशः यत्किमपि न भवति, मम केवलं सुखाय तत्, तस्मात् शीघ्रं कुरु इति। किन्तु पलितः वदति यत् नैव यदि त्वाम् अनुक्षणं मोचयामि तर्हि मम गतिः का, मां खादयित्वा गच्छसि त्वम्। यदि श्वः प्रातः मोचयामि तर्हि किरातस्य भीत्या भवान् वृक्षारोहणं करोषि, अहं च बिलं प्रति गच्छामि इति। तदा रात्रौ शनैः पलितः एकं स्नायुम् एकं रज्जुं विहाय सर्वानपि रज्जून् दंशितवान्। प्रातः खड्गहस्तः सः किरातः आगतवान्। अतीव बुभुक्षितः आसीत् सः। एनं बिडालं च दृष्टवान्, किन्तु तस्मिन् अवसरे एव तम् अन्तिमं रज्जुं मूषकः पलितः दंशयित्वा बिलं प्रति धावितवान्। एषः बिडालः लोमशश्च स्वगृहं प्रति धावितवान्। इदानीं किरातस्य भोजनस्य विषये विस्मरन्तु, तस्य जालमपि गतं। तस्मात् खिन्नः सन् किरातः गृहं प्रति गतवान्। पश्चात् लोमशः अधः आगत्य पलितस्य बिलस्य समीपम् आगत्य उक्तवान् यत् अये पलितमहाभाग, कृपया बहिरागच्छन्तु। इदानीं भवता मह्यं प्राणभिक्षा दत्ता अस्ति, तस्मात् भवान् मम गुरुः अस्ति, कृपया मद्गृहं प्रति आगच्छन्तु, अहं मम बान्धवैः साकं तव सम्मानं करिष्यामि इति। तदा पलितः उक्तवान् यत् अये महोदय, इदानीं भवान् अतीव बुभुक्षितः अस्ति, तस्मात् अयि लोमश मामेवम् आह्वयन् अस्ति नाम भवते एषा एव आशा अस्ति यत् मम खादनं कर्तव्यमिति। मैत्री वा वैरं वा तत् समयेन आगच्छति, नाम समयावसरेण आगच्छति। वयं जात्या वैरी, किन्तु अवसरेण मित्रौ, तस्मात् एवं मम पीडनं मा कुरु, कृपया गच्छ इति। किन्तु लोमशः वदति नैव तथा यत्किमपि नास्ति, कृपया मम गृहं प्रति आगच्छतु इति। तदा पलितः वदति भवतु लोमश, यदि भवते सद्बुद्धिः अस्ति तद् भवतु, किन्तु भवतः बान्धवाः किं मां त्यजन्ति, भवतः पत्नी वा पुत्रः वा माता वा पिता वा यः कोऽपि मम खादनं करिष्यति, तस्मात् मम सम्मानं मास्तु, गिन्मानमपि मास्तु, मम केवलम् एतद् आवश्यकं यत् मनःशान्तिः। यदि मयि
तावत् कृतज्ञता अस्ति तर्हि स्मृतौ मम उपकारं स्थापयित्वा इतः गच्छ इति पलितः वदति। तस्मात् खिन्नः सन् बुभुक्षितः एव लोमशस्ततः निष्क्रान्तः। अस्माभ्यं ज्ञायते यत्, so from this story what are we supposed to understand? What does Bhishma Pitamaha wants Yudhishthira as well as us to understand from this story? Let us figure it out. See, what in the story, whatever Bhishma Pitamaha told, a single person was already like ekah eva anekaihi shatrubhihi avritah. The single mouse Palita was, surrounded by various powerful enemies like the mongoose Nakula or the Vidala, that is the cat Lomasha, and then the owl, that is the Uluka, which is in the tree. But because of his Samaya Spurti, that is of his brain, Palita was able to save his life and yet save the life of the cat. Not because of he had some pity on the cat, but because he used his brain, saying that whenever you are surrounded by enemies, you have to find out which enemy has which need or which weakness and try to befriend him by offering to help him out in his need or help him fix his weakness. This is what Bhishma Pitamaha wants us to understand from this beautiful story. Shri Krishna Arpanamastu. Dhanyavadah.